स्कन्दः अथ षडशीतितमोऽध्यायः 86th chapter from 21st श्लोका तेभ्यस्त्ववीक्षण विनष्टतमिष्टदिग्भ्यः लोकगुरुरट्टदृशं च यच्छन् निगन्तुकरणं स्वयशोषु भग्नम् भूतं सुरैर्विरगाचनकैर्विदेहा उत्तमाकर्ण्य पौराजानपदा नृप तार्गणपाणयः उत्तम श्लोकं प्रीत्युत्फुल्लाशयाः श्रुतपूर्वान् तथा मुनिः ग्रहाय सम्प्राप्तं जगद्गुरुम् देवश्च पादयोपेदतु प्रभु स्वानुग्रहाय सम्प्राप्तं द्विजैः युगपत् संहताञ्जलि भगवानदभिप्रीत्य द्वयो प्रियचिकीर्षया सर्गेऽहं भाव्यों तदलक्षितः
स्वगृहं गतान् मानीतेषु आसनाग्रेषु सुखासीनान् महामनाः उद्दर्श हृदयास्त्राविलेक्षणः ददङ्घ्रीन् प्रक्षाल्य ददपो लोकपावनी कुटुम्बो वहन्मूर्ध्ना पूजयं चक्र ईश्वरान् कल्पदूपदीपार्घ्य गोवृषैः वाचा मधुरया प्रीणन्निदमाहान तर्पितान् अन्तर्गतो विष्णोः संस्पृशच्छनकैर्बुधा सर्वभूतानाम् आत्मा साक्षी स्वदृग्विभो भोजन स्मरतां दर्शनं गतः कर्तुम् अस्मद्दृग्गोचरो भवान् भक्तानेनानन्तः श्रीरजः प्रियः चरणा भोजमेवं विद्विसृजेत् पुमान् शान्तानां मुनीनां यस्त्वमत्पदः निशिम्यमानां शान्तानां मुनीनां यस्त्वमत्पदः
यदोर्वंशे नृणां संसरतामिह तेने तच्छान्तिं त्रैलोक्यवृजिनापहम् नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे नारायणाय सुशान्तं तप ईयुषे नारायणाय जये शान्तं तप ईयुषे नारायणाय जये शान्तं तप ईयुषे नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे नारायणाय जये शान्तं तप ईयुषे चिद्भूमन् गृहान् वो निवसद्विजैः पादरजसादप्ति मे कुलम् मंत्रितो नाज्ञा भगवान् लोकभावनः कल्याणं मिथिला नरयोषिता देवोच्युतं प्राप्तं स्वगृहान् जनको यथा तु संहृष्टो धुन्वन्वासो ननर्तः श्वेतानानेतेषु विवेश्य सः तेन अभिनन्द्याङ्घ्रीन् सभार्यो अवनिजे मुदा चक्र उद्धर्षो लब्ध सर्वमनोरथः क्षीर शिवामृताम्बुभिः
मृदासुरभ्या तुलसी कुशाम्बुजैः आराधयामास यतोपपन्नया जया सत्त्वविवर्धनान्धसा फलार्हणो मास कुतो ममान्वभूत संगमः तीर्थास्पदपादरेणुभिः च स्यात्मनिकेत भूसुरैः सतर्कयामास कुतो ममान्वभूत गृहान्धकोऽपतितस्य संगमः यः सर्वतीर्थास्पदपादरेणुभिः कृष्णेन सहस्रान्वयेन बहुविधैः उपविष्टाकृतादित्यान् क्षुतदेव उपस्थितः पत्य उवाचाङ्ग्र्यविमर्शनः सुतदेव उवाच दर्शनं प्राप्तः परं परमपूरुषः शक्तिभिस्विष्ट्वा प्रविष्टो ह्यात्मसत्तया पुरुषः मनसेवात्ममायया लोकं परं स्वाप्नं अनुविश्यावभासते लोकं परं स्वाप्नम् अनुविश्यावभासते यथा गततां शश्वते अर्चतां त्वाभिवन्दताम् वदतामन्तर्हृदि भास्यमलात्मनाम् षड्वतां गदतां शश्वत अर्चतां वाभिवन्दताम् हृदिस्थोऽपि अति दूरस्थः कर्म विक्षिप्तचेतसा
बाह्योऽपि अन्त्युपेत गुणात्मना मेध्यात्मविदां परात्मने स्वात्मविभक्तमृत्यवे कारणलिङ्गमीयुचे संवृतरुद्धदृष्टये स्ववृत्यान्नः किं देव करवामहे एतदन्तो नृणां क्लेशः यद्भवानक्षिगोचरः सत्त्वं साधिस्वभृत्यान्नः किं देव करवामहे उवाच तदुक्तमित्युपाकर्ण्य भगवान् प्रणतोर्तिः पाणिना पाणिं प्रहसन् समुवाचः श्रीभगवानुवाच ब्रह्मन्ते अनुग्रहार्थाय सम्प्राप्तान् विद्यमून्मुनीन् संचरन्ति प्रियालोकान् पुनन्तः पादरेणुभिः क्षेत्राणि तीर्थानि दर्शनस्पर्शनार्चनैः समूहे पुनन्ति काले अर्हत्तमेक्षया ब्राह्मणो जन्मनाश्रेयान् सर्वेषां प्राणिनामिह विद्यया तुष्ट्या किमुमत्कलयायुतः
तपसा विद्यया तुष्टा विमत्कलया युतः तपसा विद्यया तुष्टा विमत्कलया युतः ब्राह्मणो जन्मनाश्रयामवेदान्तान्यामिहा तपसा विद्यया तुष्टा विमत्कलया युतः ब्राह्मणान्नेदीतं रूपमिच्छति ब्राह्मणान्नेदीतं रूपमिच्छति सर्ववेदमयो विप्रः सर्वदेवमयो ह्यहम् न ब्राह्मणान्नेदं रूपमेतत् चतुर्भुजम् सर्ववेदमयो विप्रः सर्ववेदमयो ह्यहम् प्रज्ञा अविदित्वैवम् अवजानन्त्यसूयवः विप्रमात्मानम् मच्चादा विद्यदृष्टयः चराचरमिदं विश्वं भावाये चास्य हेतवः चेतस्याधत्ते विप्रो मदीक्षया चेतस्याधत्ते विप्रो मदीक्षया चराचरमिदं विश्वं भावाये ब्रह्मन्मच्छ्रद्धयार्चय भेदच्युतोस्बद्धा नान्यता भूरिभूतिभिः प्रभुनादिष्टः सह कृष्णाद्विजोत्तमान् कात्मभावेन मैथिलश्चापसद्गतिम् श्रीशुकोवाच एवं स भक्तयो राजन् भगवान् भक्तिमान् भक्तभक्तिमान् आदित्य सन्मार्गं पुनर्द्वारमवतीमगात्
श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रुतदेवानुग्रहो नाम षडशीतितमोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे